तदेतरातिभीकरं नमो विभागभास्वरं नमस्सुरारि निर्जलं नदाधिकापदुद्धरं गणेश्वरं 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 महेश्वरं तमाश्रये बलात्वरं निरन्तरं समस्तलोकशङ्करं निरसदैत्यकुञ्जरं दलेधरोधरं वरं वरेवोऽत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यगस्करं पुनस्कृतं नमस्कृतातमस्करोमि भास्वरम् अरिञ्जनादिवादरञ्जनं नमोऽतिभाजनं मुरारिपूर्वनन्दनं सुरारिगर्वचरवर्णं प्रपञ्चनाशभीषणं दयन्तयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् निदान्तकान्तदन्तकान्तबन्धकान्तकात्मजम् अचिन्त्यरूपमन्तरेणमन्तराय चन्दनं रुदन्तरे निरन्तरं वसन्तमेव योगिनान्तमेव दन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमानवेन योर्वहं प्रजलपदे प्रभागके हृदिस्मरन् गणेशम् अरोगतामदोषदां स्वाहिनीं सुपुत्रदां समाहिताय दष्टभूतभृवैकसोतिराय नमामि तं विनायकं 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 मरियम में सिद्धिमान